अथ श्रीराघवेन्द्रस्तोत्रम् ओम् श्रीपूर्णबोधगुरुतीर्थपयोधिपारा कामारिमाक्षविषमाक्षशिरः पूर्वोत्तरामिततरङ्गचरत्सु हंसा देवालिसेवितपराङ्घ्रिपयोजलग्ना

अघाद्रिसम्भेदन दृष्टिवज्रः क्षमासुरेन्द्रोऽ माम् सदाजम् श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लब्ध समस्त सम्पत् देवस्वभावो दिविजद्रुमोजमिष्टप्रदो मे सततम् स भव्यस्वरूपो भव दुःखतूल सङ्घाग्निचर्यः सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेशो दुरत्यजोपप्लवसिन्धुसेतुः निरस्तदोषो निरवद्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः विद्वत्परिज्ञेय महाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्तिविज्ञानवाग्देहसुपाटवादीन् दत्त्वा शरीरोत्थसमस्तदोषान् हत्वा सनो व्याद्गुरुराघवेन्द्रः यत्पादोदकसञ्चय सुरनदी मुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः दुस्तापत्र गदाशनो भुवि महावन्ध्यासु पुत्रप्रदो व्यङ्गस्वङ्गसमृद्धितोऽग्रहमहापापहस्ते यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायितमानसाजे यत्पादपद्मपरिकीर्तन जीर्णवाचस्तद्दर्शनम् दुरितकाननदवभूतम् सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमध्वपदवर्धनः विजयीन्द्रकराब्जोत्थसुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो यतिराड् गुरुर्मे स्यात् भजापहः ज्ञानभक्तिसुपुत्रायुर्यश श्रीपुण्यवर्धनः गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतः शेषः समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते दजादाक्षिण्यवैराग्यवाक्पाटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते अज्ञानविस्मृतिभ्रान्ति संशजापस्मृतिक्षजाः तन्द्राकम्पवचकौख्यमुखा ये चेन्द्रियोद्भवाः दोषास्तेनाशमायान्ति राघवेन्द्रप्रसादतः ओम् श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भावितान्नित्यविष्टार्थास्युर्नसंशयः हन्तु नष्टका यजान् दोषादात्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातु गुरुरात्मवित् इति कालत्र नित्यम् प्रार्थना यः करोति सः इहामुत्रा सर्वेष्टो मोदते नात्र संशयः अगम्यमहिमालोके राघवेन्द्रो महायशाः श्रीमध्वमददुग्धाब्धिचन्द्रोवतु सदानघः सर्वयात्राफलावाप्त्यै यथाशक्तिप्रदक्षिणम् करोमि तव सिद्धस्य बृन्दावनगतम् जलम् शिरसाधारजाम्यद्य सर्वतीर्थफलात्तरे सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् संसारे क्षयसागरे प्रकृतितोऽगाधे सदा दुस्तरे सर्वावद्यजलग्रहैरनुपमैष्कामादिभङ्गाकुले नानाविभ्रमदुर्भ्रमे वितभयस्तोमादिफेनोत्कटे दुःखोत्कृष्टविषय समुद्धरगुरो मामग्नरूपम् सदा राघवेन्द्रगुरुस्तोत्रम् यः पठेद्भक्तिपूर्वकम् तस्य कुष्ठादिरोगाणाम् निवृत्तिस्त्वरजा भवेत् अन्धोऽपि दिव्यदृष्टि स्यादेडमूकोऽपि वाक्पतिः पूर्णाजुः पूर्णसम्पत्तिस्तोत्रस्यास्य जपाद्भवेत् यः पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्त्रितम् तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात् यद्वृन्दावनवासाद्यपङ्गुः खञ्जोऽपि वा जनः स्तोत्रेणादेन जः कुर्यात् प्रदक्षिण नमस्कृती स जङ्घालो भवेदेव गुरुराज प्रसादतः सोमसूर्योपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदम् स्तोत्रमष्टोत्तरशतम् जपेत् भूतप्रेतपिशाचादिपीडा तस्य न जायते एतत्स्तोत्रम् समुच्चार्य गुरोर्बृन्दावनान्तिके दीपसंयोजनाज्ञानम् पुत्रलाभो भवेद्ध्रुवम् परवादिजयो दिव्यज्ञानभक्त्यादिवर्धनम् सर्वाभीष्टप्रवृद्धिः स्यान्नात्रकार्या विचारणा राजचोरमहाव्याघ्रसर्पनक्रादिपीडनम् न जागतेऽस्य स्तोत्रस्य प्रभावान्नात्र संशयः यो भक्त्या गुरुराघवेन्द्रचरण द्वन्द्वम् स्मरन्यः पठेत् स्तोत्रम् दिव्यमिदम् सदा न हि भवेत् तस्य सुखम् किञ्चन किन्त्विष्टार्थ समृद्धिरेव कमलानाथ प्रसादो दयात् कीर्तिर्दिग्विदिता विभूतिरतुला साक्षी हजास्योत्र हि इति श्रीराघवेन्द्रार्य कृतम् स्तोत्रमिदम् पुण्यम् श्रीमद्भिर्षप्पटाभिधैः पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजताङ्कल्पवृक्षाय नमताम् कामधेन वे आपादमौलिपर्यन्तम् गुरूणामाकृतिम् स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिध्यन्ति च मनोरथाः दुर्वादिध्वान्तरवजे वैष्णवेन्दीवरेन्दवे श्रीराघवेन्द्रगुरवे नमोऽत्यन्त दयालवे भूकोऽपिगत्प्रसादेन मुकुन्दश जनाजते राजराजाजते रिक्तो गुरुश्रीराघवेन्द्रार्यत्वावहं शरणम् गतः आयुरारोग्यवैश्वर्यम् दत्त्वाम् रक्ष रक्षवाम् गुरुश्रीराघवेन्द्रार्यत्वावहं शरणम् गतः ज्ञानम् भक्तिम् च वैराग्यम् दत्त्वाम् रक्ष रक्षमाम् इति श्रीमदप्पणाचार्यविरचित श्रीराघवेन्द्रस्तोत्रम् हरिः ओम्